नमो नमः महोदयः, प्रणमामि। जनाः विलम्बेन आगच्छन्ति। अद्य इतोपि विलम्बः जातः जनानां कृते। दश जनाः सन्ति। एकादश। महोदयः, इदानीं प्रारम्भं कुर्मः महोदयः। नमो नमः महोदय। नमः नमः सर्वे। महोदयः, अद्य कमपि न उक्तम् अस्ति, अतः अहमेव करिष्यामि इदानीं मङ्गलाचरणम्। आम्, सर्वेभ्यः नमः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। यस्य निःश्वसितं वेदा यो वेदेभ्योऽखिलं जगत् निर्ममेतम् अहं वन्दे विद्यातीर्थमहेश्वरम्। नमः महोदय। इदानीं अस्याः 10-कक्षायाः अद्यतन व्याख्यानस्य कृते अहं पुनः एकवारं करोतु। ध्वनिः सम्यक् नास्ति। ओ करिष्यामि महोदय। इदानीं वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। यस्य निःश्वसितं वेदा यो वेदेभ्योऽखिलं जगत् निर्ममेतम् अहं वन्दे विद्यातीर्थमहेश्वरम्। आं नमः महोदय। इदानीं अस्यां धन्यवादः महोदय। अस्यां 10-कक्षायाम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः, शोभनं। परन्तु एकत्र उच्चारणे अशुद्धिः आसीत्। प्रारम्भे एव भवान् सुमनसः इति उक्तवान्। सुमनसः एकवारं पुनः कथयतु। सुमनसः सुमनसः इति एकवारं पुनः कथयतु। वागीशाद्य। ओ वागीशाद्याः सुमनसः। आरम्भं करोमि महोदय। वागीशाद्याः सुमनसः। सुमनसः न सु दीर्घ उकार नास्ति, ह्रस्व उकार अस्ति। क्षम्यतां महोदय। रामचल महोदय यः कृतवान् आसीत् तथैव अनवधानता एव अस्ति अत्र।
वागीशाद्या सुमनसा प्रतीयते यत् भवान् विरम्य सुमनसा इत्थं कथयति। एकवारं पुनः कथयतु। वागीशाद्याः सुमनसः। सम्यक् अभवत् किञ्चित्। वागीशाद्या सुमनसा साक्षात् तत्र विलम्बः न करणीयः। भवतु शोभनं। आं महोदय। अस्तु। अतएव अस्य आवश्यकता अस्ति। यतोहि उच्चारणे कुत्र कुत्र केषां दोषः भवति अस्य निर्धारणं कथं भविष्यति। सम्प्रति अहं पश्यामि यत् मधुलिका वर्मा नागता अस्ति। एषः भारती द्विवेदी अपि नास्ति। द्वयोः एकः प्रश्नः आसीत् ह्यः। भवतु यदा आगमिष्यत तदा तस्मिन् विषये विवेचनं भविष्यति। पूर्वरङ्गविषये विवेचनं करणीयमासीत्। अस्तु अग्रे भवामः, अग्रे सरामः, अर्थात् अग्रे गच्छामः। तत्र त्रिगतम् इति जातमासीत्। आगतवत्यः महोदयः ताः द्वे अपि एका का आगता मधुलिका वर्मा महोदय। परन्तु अधुना परिचितं, परन्तु एषा नागता अस्ति। भवतु आरम्भं करोमि। नहीं, पूर्वरङ्गविषये भवत्याः प्रश्नः आसीत्। आम्, तद्विषये मत्पार्श्वे एकं पुस्तकम् अस्ति, भारतीय साहित्य कोश। अस्य रचयिता अस्ति राजवंश सहाय हीरा इति। सः औरंगाबाद बिहार गया पार्श्वे एव अस्ति। औरंगाबाद, तत्र औरंगाबाद महाविद्यालये एव हिंदी विभागे सः आसीत्। राजवंश सहाय हीरा। अनन्तरम् एषः मगध विश्वविद्यालयस्य हिंदी विभागे स्थानान्तरणं प्राप्य आगतः आसीत्। तेन बृहत् कार्यम् इदं कृतमस्ति। अयं ग्रन्थः यद्यपि कोश ग्रन्थः उच्यते भारतीय साहित्य शास्त्र कोश, परन्तु भारतीय साहित्य शास्त्र इत्यस्य विश्वकोश रूपेण अस्ति। विश्वकोश रूपेण अर्थात बहु परिश्रमेण हीरा महोदयः इदं कार्यं कृतवान् अस्ति। तत्र पूर्वरङ्गविषये अनेन किं लिखितमस्ति तदेव श्रावयितुम् इच्छामि। पूर्वरङ्गविषये अत्र लिखितमस्ति, नाट्य प्रयोग के शुभारंभ से पूर्व किया गया मांगलिक विधान। अहमपि उक्तवान् आसम् यत् नाट्य प्रयोगात् पूर्व अर्थात् नाटकस्य आरम्भात् पूर्वं पूर्वरङ्गः भवति। अस्तु, नाट्य प्रयोग के पूर्व तथा नाट्य मंडप यानी रंग अर्थात रंगमंच नहीं, यत्र दर्शकाः भवन्ति तत् स्थाने। तर्हि नाट्य प्रयोग के पूर्व तथा नाट्य मंडप की विघ्न शांति के निमित्त नटों द्वारा किए गए मांगलिक गायन वादनादि को पूर्व रंग कहते हैं। इसमें यवनिका के भीतर यह एवं लिखितवान् अस्ति ऐसा अपि
इसमें यवनिका के भीतर गीत, वाद्य, नृत्य तथा पाठ आदि का प्रयोग होता है। चूंकि यह वास्तविक नाटक के प्रारंभ होने से पूर्व संपन्न होता है, इसलिए भरत ने इसे पूर्व रंग की संज्ञा दी है। अधुना नाटकस्य आरंभः नास्ति, आरंभात् पूर्वम् इदं क्रियते। यस्मात् रंगे प्रयोगोऽयं पूर्वमेव प्रयुज्यते तस्मादयं पूर्वरंगः। नाट्यशास्त्रे उक्तमस्ति। पूर्व रंग का प्रमुख अनुष्ठान नांदी गायन है। भवती उक्तवती आसीत् नांदी, नांदी अपि पूर्वरंगे एव अस्ति। पाठ्यवस्तुनः पूर्वं रंगविघ्नोपशान्तये कुशीलवा प्रकुर्वन्ति पूर्वरंगः स उच्यते इति साहित्यदर्पणे उक्तमस्ति। कुशीलवा अर्थात अभिनेता। भरत ने पूर्व रंग के 19 अंगों का वर्णन किया है तथा इनके 2 विभाग किए हैं। प्रथम वर्ग में यवनिका के भीतर संपन्न 9 पूर्व रंग विधियां हैं। नाटकस्य आरंभात् पूर्वं यत् किंचित् क्रियते तत्सर्वं पूर्वरंग मध्ये भवति। तत्र यवनिकातः 9 विषयाः सन्ति। ते सन्ति प्रत्याहार, इसमें वाद्य यंत्रों का विधान किया जाता है। अवतरण, गायक एवं गायिका का निर्देशन होता है। आरंभ, सामूहिक गीत का प्रारंभ किया जाता है। आश्रवणा, इसके अंतर्गत वाद्य यंत्रों का संतुलन निर्धारित किया जाता है। तत्र जुगलबंदी क्रियते यत् सर्वं सम्यक् अस्ति नवा। वक्त्रपाणि, इसमें वाद्य यंत्रों का स्वर संधान किया जाता है। हेलो हेलो। परिघट्टना, हरिओम हरिओम वयम कथयामः। परिघट्टना, इसमें तंत्री वाद्यों का स्वर साधन किया जाता है। संघोटना, कला निर्धारण का अभ्यास। वाद्य यंत्राणां विषये अत्र अस्ति। वाद्यं कति प्रकारकं भवति? कोऽपि कथयिष्यति? वाद्यं कतिविधम्? वाद्यं चतुर्विधं भवति। तत्, सुशिर, अनवद्य, एकम, तत्, सुशिर, अनवद्य। अकस्मात् अहमपि चिन्तितवान्। तत्, सुशिर, अनवद्य, आनद्य भवतु, मध्ये स्मरणं भविष्यति। घन घनवाद्य। घन। तर्हि तत्, सुशिर, अनद्य, अनवद्य अथवा पुनश्च घन। तर्हि इत्थं 4 वाद्ययन्त्राः भवन्ति। घन इत्यत्र यथा झाल, करताल इत्यादिकं भवति तत्। आनद्य, तबला, ढोलक इत्यादि मृदंगादयः भवन्ति। सुशिर, वंशी वादनम। तत्, वीणा इत्यादि वीणा वादनम अर्थात तंत्री वाद्य। अतएव अत्र तंत्री वाद्य अस्ति। तंत्री वाद्यमेव तत् वाद्यम्। इत्थं 4 वाद्ययन्त्राः भवन्ति। घन कथं न
समासित भवतु भवती स्मारितवती यतो हि भवती तु गायिका अस्ति न भवतु तर्हि इत्थं परिघट्टना अर्थात इसमें तंत्री वाद्यों का स्वर साधन किया जाता है। संघोटना कला निर्धारण का अभ्यास। मार्गासारी भिन्न भिन्न प्रकार के वाद्य यंत्रों के स्वर का समन्वय। भिन्न भिन्न प्रकार के वाद्य यंत्रों के स्वर का समन्वय बैठाना। और आसारी इसके अंतर्गत नर्तकियों के पाद संचालन की कला एवं लय का निर्धारण होता है। अर्थात नाटके एतेषाम् आवश्यकता भविष्यति अतएव पूर्वम् एतेषां सन्नद्धता भवेत् सर्वे सम्यक् रूपेण सज्जाः भवेयुः। पुनः 10 विषयाः ये सन्ति ते यवनिकातः बहिः भवन्ति। यवनिका के बाहर पूर्व रंग की 10 प्रयोज्य विधियां हैं। गीतक देव कीर्तन एवं तांडव की प्रधानता। कस्यापि देवस्य स्तुति रूपेण किंचिदपि भवेत् यत्र तांडवादिकं भवितुमर्हति। उत्थापन इसमें नांदी पाठ करने वाले मंगलोत्सव का आरंभ करते हैं अर्थात नांदी पाठ अपि अत्रैव पूर्वरंगे एव। परिवर्तन सूत्रधार का 4 बार परिक्रमा कर इंद्र की वंदना तथा जर्जर की स्तुति करना। सूत्रधारा किं करोति बाण चतुष्टयम् परिक्रमां करोति। इंद्र देवता की तथा जर्जर की स्तुति करता है। इंद्रस्य स्तुतिं करोति पुनश्च जर्जरस्य। जर्जर इति शब्दः अपि मया प्राप्तः अस्ति नाट्यशास्त्रे। वंशखण्डः एषः भवति। अब वंशे अग्रिम भागे तत्र बहवः तस्य भेदाः भवन्ति अर्थात तत्र इत्थं भवति यत् केवलं पूर्णं वंशखण्डः न भवति अत्र तत्र बहवः तस्य कट् तत्र भवन्ति। इत्थं जर्जर इत्यस्य उल्लेखः भवति। यः सूत्रधारस्य हस्ते भवति अस्य उल्लेखः अस्ति। इंद्रस्य स्तुतिः भवति। इंद्रध्वज इत्यस्यापि उल्लेखः नाट्यशास्त्रे प्राप्यते। भवतु इत्थं पूर्वरङ्गे बहवः विषयाः सन्ति अर्थात नाटकस्य आरम्भात् पूर्वं बहूनि कार्याणि सूत्रधारेण सम्पादनीयानि भवन्ति तदा नाट्यं भवति। इत्थं परिवर्तनम्। पुनः नांदी सूत्रधार का स्तुतिवाचन आशीर्वचन करना तथा मंगलाशंसा का पाठ करना। इदम नांदी। उत्थापन मध्य अस्ति। इसमें नांदी पाठ करने वाले मंगलोत्सव का आरंभ करते हैं अर्थात नांदी इति यत् भवति ततः पूर्व तस्य आरंभ परिवर्तन। पुनः शुष्का वकृष्ट सूत्रधार का जर्जर श्लोक का पाठ करना। सह जर्जर श्लोकस्य पाठं करोति। रंगद्वार आंगिक तथा वाचिक अभिनय का प्रथम प्रयोग। चारी इसमें श्रृंगार रस का प्रसार होता है। श्रृंगार रसस्य प्रसारः भवति तस्य प्रयोगः क्रियते। पुनः महाचारी तत्र रौद्रस की अभिव्यक्ति होती है अर्थात चारी मध्ये श्रृंगार रसस्य महाचारी मध्ये रौद्र रसस्य अभिव्यक्ति भवति। पुनः विगत सूत्रधार पारिपार्श्विक एवं विदूषक का इतिवृत्त संबंधी कौतूहल पूर्ण संवाद। नाटके किम इतिवृत्तम् अस्ति
तद विषये परस्परम यदा एते त्रयः वार्तालापं कुर्वन्ति तत् कथ्यते विगत इति। पुनः प्ररोचना विषय तो अस्माभिः ज्ञातमेव। कथा वस्तु का परिचय तथा कवि की प्रशंसा कर सामाजिकों में अभिरुचि जगाना प्ररोचना। इत्थम नव तथा दश नवदश विधयः भवन्ति पूर्वरङ्गस्य। इत्थम पूर्वरङ्गे बहवः विषयाः सन्ति। नाट्यशास्त्रे पंचमे अध्याये 21तः 30 पर्यन्तम् अस्य उल्लेखः अस्ति। भरत और भारतीय नाट्य कला पृष्ठ 298 से 299। इत्थम पूर्वरङ्ग विषये उल्लेखः अस्ति। भवतु तर्हि पूर्वरङ्गस्य ज्ञानम् अस्माभिः प्राप्तम्। नहीं अहं तु जानामि स्म यत् पूर्वरङ्गः तु अस्ति, पूर्वं नाटकात् पूर्वं भवति स्म, परन्तु पूर्वरङ्गे के विषयाः भवन्ति एषः विषयः मम स्मरणे नासीत्। भवतु तर्हि इदं जातमासीत् प्रपञ्चः जातः आसीत्, त्रिगतं जातमासीत्। अग्रे छलनम् इति विथ्यङ्गम्। प्रियाभैरप्रियैर्वाक्यैर्विलोभ्य छलनाच्छलम्। प्रियाभै अप्रियै वाक्यै विलोभ्य छलनाच्छलम्। प्रियाभै प्रिया आभा यस्यां ते तै प्रियाभै, अर्थात प्रियवत प्रतीयमाना विषय प्रियाभै। अप्रिय वाक्यै वस्तुतः कथ्यते प्रिय वाक्य रूपेण, परंतु तस्य अभिप्रायः वस्तुतः अस्ति अप्रिय वाक्यम्। इत्थं विलोभ्य प्रलोभनद्वारा यदा कस्यापि छलना क्रियते तत् छलनमस्ति। अर्थात वाक्यम् इत्थं कथ्यते यत् यस्मिन् वाक्ये प्रियं वाक्यं भवति, परन्तु तस्य अभिप्रायः वस्तुतः अप्रियः भवति। अनेन प्रकारेण विलोभनं यद् भवति तेन विलोभनेन छलनं यद् भवति तदेव छलनम् इति विथ्यङ्गम्। यथा वेणीसंहारे भीमार्जुनौ। वेणीसंहार नाटके अस्य भट्टनारायणः रचयिता अस्ति। तत्र भीमार्जुनौ आगच्छतः तौ आगत्य वदतः द्वौ कर्ता द्यूतच्छलानां जतुमय शरणोद्दीपनः सोऽभिमानी या दुःशासनादेर्गुरुरनुजशता स्यांगराजस्य मित्रम् कृष्णाकेशोत्तरीयव्यपन नयनपटुः पाण्डवा यस्य दासाः क्वास्ते दुर्योधनौसौ कथयत नरुषा द्रष्टुमभ्यागतौ स्वः। अत्र अस्ति किं यत्
मेरी संज्ञा में भीम और अर्जुन दुर्योधन के सेवकों से कहते हैं। दुर्योधनम ते अन्वेषयन्ति पांडव अन्ते महाभारत युद्धस्य अन्ते किं जातमासीत् दुर्योधन एकस्मिन् तडागे गत्वा लुप्तः तदा पांडवाः तस्य अन्वेषणं कुर्वन्तः तत्रापि आगतवन्तः तत्र द्वौ अर्थात भीमार्जुनौ कथयतः दुर्योधनस्य ये सेवकाः सन्ति तान् प्रति किं कर्ता द्यूतच्छलानां जतुमय शरणोद्दीपनः सोऽभिमानी द्यूतच्छलानां कर्ता द्यूत माध्यमेन छलपूर्वकं कार्यं यः करोति तादृशः सः जतुमय शरणोद्दीपनः सोऽभिमानी जतु इति शब्दः तस्य कः अर्थः लाक्षा इति जतु इति लाक्षायाः विकल्प रूपेण शब्दः अस्ति पर्याय रूपेण तर्हि जतुमय शरणोद्दीपनः सोऽभिमानी सः किं कृतवान् आसीत् दुर्योधनः पाण्डवानां हननार्थं तेन किं तस्य मातुलः आसीत् शकुनिः तेन कृतम् आसीत् यत् लाक्षागृहस्य निर्माणं कृतम् आसीत् लाक्षागृहस्य निर्माणं कः कृतवान् आसीत् कोऽपि कथयिष्यति लाक्षागृहस्य निर्माणं कः कृतवान् आसीत् सः आसीत् पुरोचनः कुत्रापि नाम अस्ति किम् पुरोचनः आसीत् तत्र पाण्डवाः भस्मीभूताः भविष्यन्ति एतदर्थमेव तेन योजना कृता आसीत् तर्हि इत्थं येन कृतम् आसीत् सः अभिमानी दुर्योधनः राजा सः तु राजा रूपेण आसीत् दुर्योधनः दुःशासनादेर्गुरुः अनुजशतस्याङ्गराजस्य मित्रम् दुःशासनादेः गुरुः यः अग्रजः भवति सः गुरुः अपि भवति श्रेष्ठः भवति अनुजशतस्याङ्गराजस्य मित्रम् एते दुःशासनादयः शत अनुजाः पुनश्च अंगराजस्य मित्रम् अंगराजः कः कर्ण अंगदेशः कः अंग बंग कलिंग इति त्रयः देशाः तस्मिन् समये आसन् अंगः अंगस्य भाषा आंगिका इति मैथिलीतः काचित् भिन्ना भाषा आंगिका इति आंगिका विषये एव एषः ग्रियर्सनः कथयति तस्य किञ्चित् भिन्नं नाम दत्तवान् अस्ति देवगृहे मधुपुरे वसति रामचल यादवः कथयतु ग्रियर्सनेन अंगिका भाषायाः कृते किं नाम दत्तमासीत् अत्र खोट्टा भवति न खोट्टा नास्ति अंगिका इत्यस्याः तेन नाम दत्तमस्ति छिकाछिकी भाषा विज्ञानस्य अयं विषयः अस्ति
तेन छिकाछिकी इत्थं छिकाछिकी रूपेण ते तत्र वदन्ति। अत एव ग्रियर्सनः अङ्गिकायाः नामकरणमेव कृतवान् आसीत् छिकाछिकी भाषा। लिंग्विस्टिक् सर्वे ऑफ इंडिया इति ग्रन्थे तेन अङ्गिकायाः नामकरणं कृतमस्ति। ग्रियर्सन विषये जानन्ति भवन्तः? ग्रियर्सनः 18 खण्डेषु लिंग्विस्टिक् सर्वे ऑफ इंडिया सम्पूर्णस्य भारतस्य भाषाणां तेन सर्वेक्षणं कृतमस्ति। बहु उत्कृष्टं कार्यमस्ति। अधुना पर्यन्तं ये भाषा वैज्ञानिकाः भवन्ति तस्य खण्डनार्थं ते प्रयतन्ते, परन्तु तस्य यत् सर्वेक्षणम् अस्ति तत् सर्वेक्षणं बहु महत्वपूर्णम् अस्ति। सः वस्तुतः तस्मिन् समये मधुबनी जिला जनपद रूपेण नासीत्। तत्र सः एसडीओ आसीत्। गया मध्ये अपि एसडीओ आसीत्। इत्थं बिहारे एव सः आसीत्। तेन इत्थं विस्तृतं कार्यं कृतमस्ति। अस्तु, तर्हि अंगदेशस्य अधिपः आसीत् कर्णः। अंगदेश अर्थात् भागलपुर मुंगेर इति। मुंगेर नगरे एव कर्णचौडा इति स्थानमस्ति। तत्र सम्प्रति योग विश्वविद्यालयः चलति कर्णचौडा मध्ये। इत्थं भागलपुर मुंगेर मुख्य रूपेण द्वौ प्रदेशौ अंगदेशे आस्ताम्। पुनश्च बंग, बंगाल, कलिंग, उत्कल, उड़ीसा इति। अस्तु, तर्हि राजा दुःशासनादेः गुरुरनुसृतता शांगराजस्य मित्रम्। अंगराजस्य सः मित्रम् अर्थात् कर्णस्य मित्रम् आसीत्। कृष्णाकेशोत्तरीय व्यपनयन पटु। कृष्ण कस्याः नाम कृष्ण अस्ति? द्रौपद्याः द्रौपदी महोदय। द्रौपद्याः नाम कृष्ण अस्ति। तर्हि द्रौपद्याः केशस्य उत्तरीयस्य च संहरण विषये यः पटुः आसीत्। पांडवाः यस्य दासाः, यस्य दासरूपेण पांडवाः जाताः आसन्, वास्ते दुर्योधनासौ। अधुना सः दुर्योधनः कुत्र निवसति? कथयत न रुषा द्रष्टुमभ्यागतोऽसौ। रुषा, रुषा अर्थात् क्रोधपूर्वकं वयं न प्रश्नं कुर्मः। केवलं वयम् एतादृशः यः महान् दुर्योधनः अस्ति तस्य दर्शनार्थम् आवाम् आगतवन्तौ स्व। भीमार्जुनौ वदतः यत् एतादृशः यः महान् जनः दुर्योधनः अस्ति तस्य दर्शनं कर्तुम् आवाम् आगतवन्तौ स्वः। क्रोधः नास्ति, क्रोध कारणात् नैव आवाम् आगतवन्तौ। इत्थम् अत्र किमस्ति? प्रिय वाक्यम् अस्ति परन्तु अप्रियः भावः तत्र आगच्छति। प्रकारेण अत्र छलनात् छलनम् इति। तर्हि इत्थं छलनम् इति विच्छिन्नम् भवतु। अग्रे अथ वाक्येली। अग्रे अस्ति वाक्येली। विनिवृत्त्यास्य वाक्येली द्विस्त्रिः प्रत्युक्तितोऽपि वा।
विनिवृत्त्यास्य वाक्केली अस्य अर्थात अस्य कस्यापि वाक्यस्य विनिवृत्त्य किंचित तस्य समापनं कृत्वा वाक्केली द्विस्त्रि प्रत्युक्तितोऽपि वा वाक्केली द्विविधा भवति तत्र द्वितीया त्रि प्रत्युक्तितोऽपि वा त्रिभिजनै परस्परम् उक्ति प्रत्युक्ति रूपेणापि भवति अर्थात वाक्केली इत्यस्याः भेदद्वयं भवति। प्रथमे भेदे किं भवति यत् किमपि वाक्यं प्रचलति तस्मिन् वाक्ये एव अकस्मात् तस्य प्रसंगस्य किंचित भिन्न रूपेण आगमनं भवति अर्थात सः प्रसंगः परिवर्तितः जायते। द्वितीया वाक्येली का भवति यत्र द्वित्रा परस्परं वार्तालापं कुर्वन्ति। अधुना अस्य उदाहरणम् अस्येति वाक्यस्य प्रकाण्ड उत्तररामचरिते अयं बहु प्रसिद्धः अस्ति प्रायः सर्वे भवन्तः जानन्ति। वासन्ती कथयति रामं प्रति उपालम्भः अत्र अस्ति। उपालम्भः अर्थात् उलाहना। रामः किं कथयति स्म सीतायाः विषये त्वं जीवितं त्वमसि मे हृदयं द्वितीयं त्वं कौमुदी नयनयोः अमृतं त्वं इत्यादिभिः प्रियसतैः अनुरुध्य मुग्धां तामेव शान्तमथवा किमतः परेण। वासन्ती रामं प्रति कथयति यत् भवान् तु इत्थम् आसीत् यत् सीतायाः विषये कथयति स्म यत् त्वं जीवितं त्वमसि मे हृदयं द्वितीयं हृदयं त्वं कौमुदी नयनयोः नयनयोः मम कौमुदीवत् अस्ति अमृतं त्वमङ्गे त्वम् अमृतवत् इत्यादिभिः प्रियसतैः अनुरुध्य मुग्धां तां सीतां प्रियसतैः वाक्यैः तां सीतां भवान् संबोधयति स्म। अधुना तामेव शान्तम् अथवा किमतः परेण। अधुना किं जातम् यत् भवान् अथवा किमतः परेण न अग्रे किञ्चिदपि अहं न वदिष्यामि इत्थम् उक्त्वा सा विरमति मध्ये एव विरमति। अर्थात् अधुना कथनस्य आवश्यकता एव नास्ति। ये भवान् तु इत्थं कथयति स्म परन्तु भवान् स एव भवान् सीतां किञ्चिदपि वक्तव्यं नास्ति। अनेन प्रकारेण सीतायाः सम्बोधनं करोति स्म। अधुना स एव भवान् इतः परम् अहं किञ्चिदपि न वदिष्यामि। तर्हि अत्र किमस्ति विनिवृत्त्यास्य वाक्येली वाक्यं चलति परन्तु तस्य वाक्यस्य समाप्तिः न जायते तस्य मध्ये स्थगनं जायते अतएव अत्र वाक्येली। द्वितीयम् अस्ति वाक्येल्याः उदाहरणम् उक्ति प्रत्युक्तितो यथा रत्नावल्यां रत्नावली विदूषकः कथयति
मदनिके मामप्येतां चर्चरीं शिक्षय। किमपि विशेष कोऽपि यन्त्रविशेषः अस्ति, सः विदूषकः जानाति अपि अथवा न जानाति। वो मदनिके मामपि एतां चर्चरीं शिक्षय, एषा चर्चरी या अस्ति भवत्याः हस्ते, चर्चरी कथं वाद्यरूपेण प्रयोक्तव्या अस्ति तां मह्यमपि शिक्षय। मदनिका कथयति हताशा तस्य प्रशंसां करोति, न खलु एषा चर्चरी द्विपदी खण्डकं खलु एतत्। सा कथयति अरे एषा चर्चरी नास्ति, अयं यन्त्रः तु द्विपदी खण्डकम्, इदं द्विपदी खण्डकम् अस्ति। तर्हि चर्चरी इति श्रुत्वा सा कथयति यत् न, एषा चर्चरी नास्ति, अपि तु द्विपदी खण्डकम् इदमस्ति। तदा विदूषकः पुनः कथयति भवति किमेतेन खण्डेन मोदकाः क्रियन्ते। खण्ड इति शब्दः अस्ति तत्र, द्विपदी खण्डकम्। तर्हि सः कथयति अच्छा भवतु, तर्हि अनेन किं मोदकानां खण्डः क्रियते। सः तु विदूषकः अस्ति, सर्वदा मोदकप्रियः अस्ति। मदनिका कथयति नहीं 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 नहीं, पठ्यते खलु एतत्, अनेन तु पठनं भवति। प्रश्नः कः, उत्तरं किम्, पुनः प्रश्नः कः, उत्तरं किम्। सा कथयति कि ये क्या चर्चरी है, नहीं चर्चरी मुझको भी सिखाओ। तो कहती है वो मदनिका कि अरे चर्चरी नहीं है, ये द्विपदी खंडक है। तो खंडक शब्द सुनकर वो कहता अरे वो खंड वही जो इससे लड्डू को तोड़ा जाता है। तब कहती है कि हाँ हाँ, लड्डू को तोड़ने वाला ही नहीं है, इसे पढ़ा जाता है। पढ़ने की बात कहाँ से आ जाएगी। लेकिन अनेन प्रकारेण कः प्रश्नः किम् उत्तरम् इत्थं यस्य प्रयोगः एतादृशः यः प्रयोगः भवति सः प्रयोगः वाक्ये। तर्हि इत्थम् अत्र वाक्ये अस्ति। वस्तुतः एते विषयाः ये ग्रन्थाः सन्ति तेन नाटकेषु रमणीयतायाः सम्पादनं क्रियते, अत एव नाटकं रम्यते। मध्ये मध्ये यदि नाटकेषु रमणीयता न भविष्यति तदा दर्शकाः रङ्गशालातः बहिः गमिष्यन्ति। अत एव मध्ये मध्ये इत्थं किञ्चित् किञ्चित् नाटककारैः योज्यते। अस्तु, अग्रे अस्ति अधिबलम्। वाक्येली तदनन्तरम् अधिबलम्। अन्योन्यवाक्याधिक्योक्ति स्पर्धयाधिबलं भवेत्। स्पर्धया अधिबलं भवेत्। स्पर्धा स्पर्धा का भवति, परस्परं मित्रेषु स्पर्धा भवति। अर्थात् अहम् अधिकान् अंकान् प्राप्स्यामि इति यदा स्पर्धा भवति, अहम् अधिकः योग्यः भविष्यामि, अहम् अधिकं पठिष्यामि, एतादृशी या स्थितिः भवति सा स्पर्धा इति कथ्यते। अत्र किमस्ति, अन्योन्यवाक्याधिक्योक्ति। एकः अपरस्मात् अधिकम् अन्योक्तिरूपेण वाक्यं वदति स्पर्धापूर्वकं। यत् अहम् एतादृशः अस्मि तर्हि द्वितीयः कथयति न, अहम्
भवतः अपि उपरि अस्मि। इत्थं यदा वार्तालापः भवति तत् अधिबलम् इति कथ्यते। यथा वेणीसंहारे एव भीमः कथयति सकलरिपुजयासा यत्र बद्धासुतैस्तैः तृणमिव परिभूतो यस्य गर्वेण लोकः रणशिरसि निहन्ता तस्य राधासुतस्य प्रणमति पितरौ वां मध्यमः पाण्डुपुत्रः। इत्युपक्रमे राजा कथयति अग्रे, अरे नाहं भवानिव विकथना प्रगल्भः किन्तु प्रक्ष्यन्ते न चिरात् सुप्तं बान्धवास्त्वां रणाङ्गने मद्गदा भिन्नवक्षोस्ति वेणिका भङ्गभीषणम्। इत्यन्तेन भीम दुर्योधनयोरन्योन्य वाक्यस्याधिक्योक्तिरधिबलम्। अत्र अस्ति किम्, यत् पूर्वं भीमः स्वस्मिन् विषये कथयति यत् अहम् एतादृशः अस्मि, तदा दुर्योधनः कथयति यत् भवान् तु इत्थमेव प्रलापं करोति। तत्र शब्दः एकः आगतः अस्ति विकथन। विकथन इति शब्दः पूर्वमपि आगतः अस्ति, अविकथन अविकथन इति, बकबक करने वाला विकथन। अविकथन या शांत रूपेण भवति सा। तर्हि भवान् तु विकथन अस्ति परन्तु नाहं विकथन अस्मि इति दुर्योधनः कथयति। तर्हि अत्र परस्परं स्पर्धापूर्वकं वाक्यानाम् आदान प्रदानं भवति, अतएव अत्र अधिबलम् इति। भीमः कथयति पूर्वं सकलरिपुजयासा यत्र बद्धासुतैस्तैः। अत्र अस्ति किम्, एषः भीमः पितरौ पार्श्वे अर्थात धृतराष्ट्र गान्धारी धृतराष्ट्रयोः पार्श्वे आगत्य तौ प्रणमति। तर्हि प्रणमति पितरौ वां मध्यमः पाण्डुपुत्र। वाम अर्थात युष्मान् द्वयोः एषः पाण्डुपुत्रः प्रणमति। अन्तिमे चरणे अस्ति एषः मध्यमः अर्थात भीमः द्वयोः प्रति प्रणामं निवेदयति। कीदृशः भीमः? तत्र अस्ति सकल रिपुजयासा यत्र बद्धासुतैस्तैः सुतैः तव पुत्रैः सकल रिपुजयासा संपूर्ण समग्रानां रिपूनां शत्रूणां नाशः यः करिष्यति तृणमिव परिभूतो यस्य गर्वेण लोकः। तृणम् इव यस्य लोकः गर्वेण परिभूतः इति सः गर्वपूर्वकं कथयति स्म यत् तृणवत् अहं मन्ये समग्रं लोकम्। तादृशः रणशिरसि निहन्ता तस्य राधासुतस्य राधासुतः कर्णः या पालितवती आसीत् तस्याः नाम राधा आसीत्। तर्हि राधासुतः अर्थात कर्णः रणशिरसि निहन्ता तस्य अहं रणे हननं कृतवान् अस्मि। तादृशः अहं पितरौ प्रणमामि। अर्थात अधुना तु सः एव एकः आसीत् यः इत्थम् आसीत् येन भवन्तः सर्वे कथयन्ति स्म यत् यदा कर्णः अस्ति तर्हि विजयश्री अस्माकम् अस्ति, परन्तु सः हतः।
तदा राजा दुर्योधन कथयति अरे नाहं भवानी व विकथना प्रगल्भा अहं तथा विकथना रूपेण प्रगल्भतां न करोमि बहु वाचालतां न करोमि किन्तु प्रक्षन्ति न चिरात् सुप्तं बान्धवास्त्वं रणाङ्गने मद्गदा भिन्न वक्षोऽस्ति वेणिका मंग भीषणम् परन्तु तव बान्धवाः ये भविष्यन्ति ते रणाङ्गने चिरात् सुप्तं प्रक्षन्ति प्रदर्शनं मम भविष्यति तत् सर्वे द्रक्ष्यन्ति किं द्रक्ष्यन्ति मद गदा भिन्न वक्षोस्थि वेणिका भंग भीषणम् यत् मम गदायाः प्रहारेण सर्वेषां वक्षस्थलानि भिन्नानि भविष्यन्ति इत्थं सर्वेषां वेणिकानां भंगादिकं भविष्यति तत् इत्थं सर्वे मम कृत्यं सर्वे द्रक्ष्यन्ति सः कथयति यत् अधुना तु भवतः पार्श्वे एकः कर्णः आसीत् सः मया हतः तदा एषः कथयति दुर्योधन भवतु भवान् तु बहु वाचालतां करोति वस्तुतः अग्रे रणे भवान् अथवा भवन्तः ये बान्धवाः भविष्यन्ति ते सर्वे द्रक्ष्यन्ति यत् केन प्रकारेण अहं सर्वेषां नाशं कृतवान् अस्मि स्वगदा प्रहारेण तर्हि इत्थं परस्परं यः स्पर्धारूपेण वाक्यमस्ति वाक्योक्तिः अस्ति तत्र अधिबलम् इति अस्तु इत्यन्तेन भीम दुर्योधनयोः अन्योन्यवाक्यस्यादित्योक्ति अधिबलम् भवतु एतावदेव अत्र मम एकः प्रश्नः अस्ति पितरौ इति शब्दः कथं भवति माता च पिता च इति पितरौ द्वन्द्व समासः अस्ति अत्र महोदय एक शेष द्वन्द्वः अच्छा किञ्चित् भिन्नमपि भवति किल पितरौ इत्यत्र समासे कृते माता च पिता च किञ्चित् भवति किल कोऽपि सुबोध नहीं सुबोध तु गतवान् कोऽपि नमो नमः महोदय इतरेतर एकः शब्दः प्रयोगं कुर्वन्ति भाषायां नहीं पितरौ इत्यस्य माता च पिता च इति विग्रहः अस्ति तस्य समासे कृते पितरौ इति परन्तु अन्यत् अपि भवति किञ्चित् किं भवति पितरौ इत्यस्य स्थाने किञ्चित् अन्यदपि भवति माता पितरौ अपि भवति केवलं पितरौ न भवति माता पितरौ अपि भवति तस्यापि प्रयोगः कर्तुं शक्यते किम् एकः प्रयोगं कुर्वन्ति इतरेतरः अरे इतरेतर द्वन्द्वरूपेण अस्ति द्वन्द्व समासे तत्र चत्वारः द्वन्द्वाः भवन्ति तेषु द्विविधं द्वन्द्व समासे भवति तत् सः भिन्नः विषयः मम प्रश्नः अस्ति माता च पिता च इति विग्रह तस्य समासे भवति पितरौ इति पुनः पितरौ इत्यस्मिन् स्थाने माता पितरौ अपि भवति इत्यहम् उक्तवान् तर्हि माता पितरौ अपि भवति सर्वे स्मरन्ति पितरौ अपि भविष्यति
माता पितरौ अपि भविष्यति, परन्तु तस्य प्रयोगः प्रायः न भवति। अधुना अन्य प्रश्नः, माता पितरौ अभवत्, एतदतिरिक्तम् एकः अन्यः अपि भवति। माता च पिता च इत्यस्य समासे, माता च पिता च इति विग्रह, तस्य समासे पितरौ भवति। पुनः अहम् उक्तवान् माता पितरौ अपि भवति, परन्तु तृतीयमपि एकं रूपं भवति। कोऽपि न स्मरति। मातृपितरौ भविष्यति वा? तत्र एकं सूत्रम् अस्ति, मातृपितरौ। नमो नमः महोदय। मातृशब्दः तु पिता शब्दस्य शब्दमध्ये प्रथमा द्विवचने पिता पितरौ पितरः। हाँ, नहीं, पुनः एकवारं मम प्रश्नः अस्ति यत् विग्रहवाक्यमस्ति माता च पिता च तस्य पितरौ इति एकशेषद्वन्द्वे रूपम् अभवत्। यदि एकशेषद्वन्द्वं न कुर्मः तदा माता पितरौ अपि भवति। वक्तुमिच्छति? अर्थात पितरौ अपि भविष्यति, माता पितरौ अपि भविष्यति, तत्र एकशेषद्वन्द्वः नास्ति। तर्हि पितरौ तु अस्ति एव, माता पितरौ अपि भवति, परन्तु मम एकः प्रश्नः अस्ति, इतः भिन्नम् एकम् अपरमपि अस्ति। पितरौ अपि भवति, माता पितरौ भवति, पुनश्च एकम् अपरमपि भवति। किं भवति? एषः प्रश्नः भवति। अहमेव वदामि, परन्तु भवन्तः स्मरिष्यन्ति, एकं सूत्रम् अस्ति अष्टाध्याय्याम् अथवा सिद्धान्तकौमुद्यां, मातर्पितराचाम्। स्मर्यते? कः कः स्मरति? मातर्पितरा विदीचाम्। आं महोदयः, अस्ति इदं सूत्रम्। औदिच्या ये भवन्ति। तर्हि उत्तरप्रदेशेषु ये निवसन्ति ते इत्थमपि कुर्वन्ति मातर्पितरौ इति। मातर्पितरा विदीचाम्। इत्थम् त्रयः त्रीणि रूपाणि जायन्ते। माता च पिता च इत्यस्य समासे पितरौ भवति, माता पितरौ भवति, मातर्पितरौ च भवति। वस्तुतः अयमेव प्रश्नः मया कृतः आसीत्। एकः अस्ति मिथिला विश्वविद्यालये प्रोफेसर् इत्यस्य साक्षात्कारः आसीत्। तस्य बहु उत्कृष्टं नाम अधुना न वदिष्यामि। तस्य बहु उत्कृष्टं कार्यमस्ति समास प्रकरणे। अत एव मया समासस्यैव प्रश्नाः ते कृताः आसन्। मम एषः प्रश्नः आसीत् यत् माता पिता च इत्यस्य समासः कः भविष्यति? सः उक्तवान् पितरौ। पुनः उक्तवान् यत् द्वितीयः कोऽपि, पुनः सः माता पितरौ न उक्तवान्। पुनः अहम् उक्तवान् यत् भवतः कार्यं बहु बृहद् अस्ति समास प्रकरणे, तथापि
तथापि यदि न भवान् कथयिष्यति तर्हि कः कथयिष्यति? तत्रैव मम प्रश्नः एषः आसीत् यत् मातर्पितरावतीचामेकं सूत्रमस्ति तत्र किं भवति तेन अस्य पदस्य निर्माणं भवति तदापि सः नोक्तवान् यः तत्र यः अध्यक्षः आसीत् कुलपति सः अनेनैव कारणेन उक्तवान् यत् एषः प्रोफेसर् न भवति। तर्हि अनेन प्रकारेण सूक्ष्मतया अध्ययनं करणीयम्। वस्तुतः यः विषयः भवतः शोध विषयः अस्ति यस्मिन् विषये भवतः पुस्तकादिकम् अस्ति तस्य ज्ञानं तु सम्यक् रूपेण भवेदेव। ये विशेषज्ञाः भवन्ति साक्षात्कारेषु ते इत्थं प्रश्नान् न कुर्वन्ति ये प्रश्नाः बहिस्तात् भवन्ति। भवतः यत् कार्यमस्ति ततः एव प्रश्नाः भवन्ति। साक्षात्कार निमित्तम् अहं कथयामि यत् साक्षात्कारेषु किं भवति ते पृच्छन्ति यत् भवतः शोधकार्यं किम् अस्ति, भवान् किं किं लिखितवान् अस्ति, तर्हि तत्र यत् भवता लिखितमस्ति तदाधारीकृत्यैव प्रश्नाः जायन्ते। तस्य कार्यम् अस्ति समास प्रकरणे बहु उत्कृष्टं कार्यमस्ति मत्पार्श्वस्थस्य कार्यं, परन्तु सः तस्यापि उत्तरं न दत्तम्। अतएव पितरौ इति अधुना शब्दः आगतः तदा मम मनसि सः विषयः आगतः आसीत्। अस्तु, तर्हि पितरौ अपि भविष्यति, माता पितरौ अपि भविष्यति, मातर्पितरौ अपि भविष्यति। अद्य अधिकः समयः तथा तथापि यदि कोऽपि प्रश्नः स्यात् भवेत्। गुरुजी लघु सिद्धांत में भी दिया हुआ है पिता मात्रा द्वंद्व समास में, उसमें लिखा है माता सहोक्तो पिता वा शिष्यते माता च पिता च पितरौ माता पिता पितरौ वा। पितरौ तो अस्ति वा माता पितरौ अपि अस्ति अभवत् जी। पुनः माता पितरावतीचा सूत्रानुसारं मातर पितरौ अपि भविष्यति। गुरुजी लेकिन ये विकल्प से होता है ना, अभाव रूप में। माता च पिता ये अभाव रूप में होता है, ये विकल्प से होता है ना, अभाव रूप में जी। नहीं, विकल्प तो होगा ही ना, विकल्प तो ही है। यह भी होगा, यह भी होगा, विकल्प ही तो है। त्रयोपि प्रयोगाः तु न भविष्यन्ति, एकत्र कोऽपि एकः एव भविष्यति। अतः त्रयः अपि प्रयोगाः शुद्धाः सन्ति। त्रिषु प्रयोगेषु मध्ये भवान् कस्यापि एकस्य प्रयोगं कर्तुं समर्थः अस्ति इति। अरे एषः तु व्याकरणस्य विषयः अभवत्। ग्रामं गच्छन् तृणं स्पृशति इति अस्ति। वस्तुतः दशरूपकदृष्ट्या यदि स्यात् अथवा अधुना समयः अतिवाहितः, यदि कोऽपि प्रश्नः अद्य मनसि ज्ञातः अस्ति तर्हि सः प्रश्नः। अधुना शान्तिपाठः भवति। आं महोदय, इदानीं करोमि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमो नमः महोदय, सर्वेभ्यः नमो नमः। प्रणमामि सर। सर्वे प्रणमामि सर। नमो नमः महोदय।